हरि बोला हरि बोला हरि बोला योगिनश्चैव पश्यन्तात्मानवस्थितौ जग्नो प्राकृतात्मानो नैव पश्यन्ति चेतसः यदादित्यं गतं तेजो जगद्भासयतेऽखिलो यच्छं गामसि यच्चाग्नो तत्तेजो विद्धिमामगो गामाविश्वच भूतानि धारयादहमोजसा उष्णामीचौषधी सर्वा सोमभूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानः समायुक्ता पचमन्यं चतुर्विधौ सर्वश्च चाहं हृदि सन्निविष्टो मतस्मृतिज्ञानपकोहनं च वेदैश्च सर्वैरहमेव विद्यो वेदान्तवेदविदेव चाहो द्वावैमो पुरुषो